शिवाय। ॐ शिवकवच स्तोत्रम् विनियोगः अस्य शिवकवच स्तोत्रम् मन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप छन्दः श्री सदाशिवरुद्रो देवता ह्रीं क्लीं बीजम् श्री सदाशिव प्रीत्यर्थे शिवकवच स्तोत्र जपे विनियोगः। ॐ नमः शिवाय। ध्यानम् वज्रदंष्ट्रम् त्रिनयनम् कालकण्ठमरिन्दमम् सहस्रकरमत्युग्रम् वन्दे शम्भुम् उमापतिम् अथापरम् सर्वपुराणगुह्यम् निःशेषपापौघहरम् पवित्रम् जयप्रदम् सर्वविपत्प्रमोचनम् वक्ष्यामि शैवम् कवचम् हितायते। ऋषभ उवाच नमस्कृत्यम् महादेवम् विश्वव्यापिनमीश्वरम् वक्ष्ये शिवमयम् वरम सर्वरक्षाकरम् नृणाम् शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तसन्निविष्टम् स्वतेजसा व्याप्तनभूवकाशम् अतीन्द्रियम् सूक्ष्ममनन्तमाद्यम् ध्यायेत्परानन्दमयम् महेशम् ध्यानावधूता अखिलकर्मबन्धः चिरम् चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम् माम् पातु देवोऽखिलदेवतात्मा संसारकूपे पतितम् गभीरे यन्नाम दिव्यम् वरमन्त्रमूलम् धुनोतु मे सर्वमघम् हृदिस्थम् सर्वत्र माम् रक्षतु विश्वमूर्ति ज्योतिर्मयानन्दघनश्चिदात्मा आळोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात् यो भूस्वरूपेण विभर्ति विश्वम् पायात् स भूमेर्गिरिशोष्टमूर्तिः योपां स्वरूपेण नृणां करोति सञ्जीवनं सोवतु मां जलेभ्यः कल्पावसाने भुवनामि दग्ध्वा सर्वाणि यो नृत्यतु भूरिलीलः सकालरुद्रोवतु मां दवाग्नेः वात्यादिभीतेरखिलाच्च तापात् प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रम् कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायाधघोरो दिशि दक्षिणास्यम् कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योधिजातो वतु मां प्रतीच्याम् वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्पसमानवर्णः
त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीत्यां दिशि वामदेवः वेदाभयेष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखोऽवतानम् आमीशान् ऊर्ध्वं परमप्रकाशः मूर्धानमव्यान मम चन्द्रमौलिः भालं ममाव्यादघभालनेत्रः नेत्रे ममाव्यादभगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्युतौ मे श्रुतिगीतकीर्तिः कपोलमव्यात सततं कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः कण्ठं गिरीशो वतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः दोर्मूलमव्यान मम धर्मबाहुः वक्षः स्थलं दक्षमखान्तकोऽव्यात् ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी हेरम्बतातु मम पातु नाभिं पायात्कटीं धूर्जटिरीश्वरो मे ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात् जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः महेश्वरः पातु दिनादिया मे मां मध्यया मे वतु वामदेवः त्रिलोचनः पातु तृतीयया मे वृषध्वजः पातु दिनान्त्यया मे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं मां तदन्तरे पातु पतिः पशूनां सदा शिवो रक्षतु मां समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः वेदान्तवेद्यो वतु मां निषण्णं मामव्ययः पातु शिवः शयानम् मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः कल्पान्तकाटूपपटुप्रकोपस्फुटाट्टहासोच्चलिताण्डकोशः घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः पत्यश्वमातङ्गरथावरूढः सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनां शतमाततायिनां छिन्द्यान्यमृडो घोरकुठारधारया निहन्तु दस्यून प्रलयानलार्चिः ज्वलस्त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहः क्षवृकादिहिंस्त्रान् सन्त्रासयत्वीषधनुः पिनाकः दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुःसह दुर्यशांसि उत्पाततापविषभीतिमसद्ग्रहातिः व्याधीश्च नाशयतु मे जगताम् अधीशः ऋषभ उवाच इत्येतत्कवचं शैवं
वरदं व्याहृतं मया सर्वबाधा प्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचं उत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसंघातैः मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववरमानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचम् उत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिव सूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोष्पृशत् गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ भस्मप्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम् एष खड्गो मया दत्तः तपो मन्त्रानुभावितः शितधारमिमं खड्गं यस्यैदर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम् अस्य शङ्खस्य निर्ह्लादं ये शृण्वन्ति तवाहितः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः खड्गशङ्खाविमौ देव्यौ परसैन्यविनाशनौ आत्मसैन्यस्य पक्षाणां शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेण शैवेन कवचेन च त्रिषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यः अच्छत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पेत्र्यं गोप्तासि पृथिवीमिमास् इति भद्रायुषं सम्यग् नुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ इति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचं समाप्तम्। ॐ नमः शिवाय।